श्रीमद् वाल्मीकि रामायणं बालकांडं चतुष्पंचाशः सर्गः कौशिक भटैर् हटा नियमानत्वा चपलया चपलाया वसिष्ठं प्रति किम् मां त्यजसि इति प्रश्नः वसिष्ठ प्रेरित शबला सृष्ट सैनिकैर् विश्वामित्र सेना विद्वारणं विद्रावणं संकृत विश्वामित्रेण च अस्त्रप्रक्षेपेण uh, तत्सेनाया दूरोत्सारणम् कामधेनुं वसिष्ठोऽपि यदा न त्यजते मुनिः तदास्य शबलां राम विश्वामित्रोन् वकर्षत विश्वामित्रोन्वकर्षत नियमाना तु शबला राम रा राम राज्ञा महात्मना दुखिता चिंतया मास रुदंती शोक कर्षिता परित्यक्ता वशिष्ठेन किमहं सुमहात्मना याहं राजभृतैर्दीना ह्रियेय भृशदुःखिता किं मयापकृतम् तस्य महर्षे भावितात्मनः यन्मामनाग् यन्मामनागसम् दृष्ट्वा त्यजति धार्मिकः इति संवि सञ्चिन्तयित्वा तु निःश्वस्य च पुनः पुनः जगामवेगेन तदा वसिष्ठं परमौजसं निर्धूयतांस्तदा भृत्याच्छतशः शत्रुसूदन वेगेन पादमूलं महात्मनः शबलासा च क्रो क्रोशन्ति छेदमब्रवीत् वशिष्ठस्थ वशिष्ठस्याग्रतस्थित्वा रुदन्ति मेघनिस्वना भगवन् किं परित्यक्ता त्वयाहं ब्रह्मनस्सुत यस्य जभृता न सकाशत ये मुक्तस्तु ब्रह्मषीदं वचनमब्रवीत स्वसारमिव दुखिता न वां त्यमी शबले ना मेपकृत नयते राजा बलान्मत् महाबल नहि तुल्यं बलं मह्यं राजा त्वद्य निविशेषतः बली क्षत्रियश्च पृथिव्याः परिपतिरेव ौहिनी पूर्णा गजवाजिरथाकुल हस्तिध्वजस समाकीर्णा तेनासौ बलवत्तरः एवमुक्तावसिष्ठेन प्रत्युवाच विनीतकं वचनं वचनज्ञासा ब्रह्म शीर्मातुलप्रभं न बलं क्षत्रियस्याहुर्ब्राह्मणा बलवत्तरः ब्रह्मन् ब्रह्मबलं दिव्यं क्षत्रा च बलवत्तरम् अप्रमेयं बलं तुभ्यं न त्वया बलवत्तरः विश्वामित्रो महावीर्य तेजस्तव तु दुरासदम् नियुङ्क्ष्व मां महातेजस्त्वं ब्रह्मबलं सम्भृतां तस्य दर्पं बलं यत्नं नाशयामि दुरात्मनः इत्युक्तस्तु तया राम वसिष्ठस्तु महायशाः सृजस्वेति तदोवाच बलं परबलार्दनम्

Uh, नाशयामास शस्त्रैरुच्छवचैरपि दितान् दृष्ट्वा प्रह्लवान् शतशस्तत भूय एव सृजद्धोराच्छकान्य चकान्यवनमिश्रितान् तैरासीत् संवृता भूमि शखैर्यवनमिश्रितः प्रभावद्

तैस्ते यवन कांबोजा बर्बराश्चा कुली कृता कृता तैस्ते यवन कांबोजा बर्बराश्चा कुली इत्याशे श्रीमद् रामा यने वाली की ये आदि काव्ये बाल कांडे चतुष्पंचाशहसर